इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः ललितमोहनः तिवारी। आदौ मुख्यवार्ताः। भारतीय संविधानस्य 75 वर्षाणां गौरवपूर्ण यात्रायाः विषये अद्य पुनः लोकसभायां विशिष्टचर्चा समारब्धा। वन नेशन वन इलेक्शन इत्यनेन सम्बद्धं विधेयकद्वयं सोमवासरे लोकसभायां प्रस्तोष्यते। भारतीय रिजर्व बैंक इत्यनेन सम्प्राश्विक मुक्त कृषिऋणानां सीमां 1.6 लक्ष रूप्यकात् 2 लक्ष रूप्यकाणि यावत् वर्धितानि। दक्षिण कोरियायाम् अद्य संसदा राष्ट्रपतिः यून सुक यूल इत्यस्य अल्पकालिक सैन्यविधिः इति मार्शल लॉ इत्यस्य घोषणायां महाभियोगाय मतदानम् अभवत्। अपि च ब्रिस्बेन नगरे भारत ऑस्ट्रेलिया देशयोः मध्ये बॉर्डर गावस्कर ट्रॉफी इति क्रीडायाः तृतीया निकष स्पर्धायाः प्रथमदिनस्य क्रीडा वर्षाकारणात् समयात् पूर्वमेव समाप्तम् इति घोषितव्यम् आसीत्। अथ वार्ताः विस्तरेण। भारतीय संविधानस्य 75 वर्षाणां गौरवपूर्ण यात्रायाः विषये अद्य पुनः लोकसभायां विशिष्टचर्चा समारब्धा। अस्यां चर्चायां संसदीय कार्यमन्त्री किरेन रिजिजुः संविधान निर्माणे डॉक्टर भीमराव अम्बेडकरस्य योगदानस्य प्रशंसाम् अकरोत्। सः अवदत् यत् प्रधानमन्त्री नरेन्द्र मोदी संविधानस्य भावनानुसारं सबका साथ सबका विकास सबका विश्वास सबका प्रयास च इति मंत्रमालक्ष्य कार्यं करोति। मैं फक्र महसूस करता हूं, प्रधानमंत्री मोदी जी का जब कार्यकाल शुरू हुआ उसने संविधान को उसी स्पिरिट को मानते हुए अपना सरकार का मंत्र को इस देश का सामने में रखा। सबका साथ सबका विकास सबका विश्वास और सबका प्रयास। श्री रिजिजुः अवदत् यत् स्वतन्त्रतायाः परं देशे प्रत्येकस्य नागरिकस्य समानाधिकारः सुनिश्चितः अस्ति। सः अवदत् यत् देशे अल्पसंख्यकानां विरुद्धं कोऽपि भेदभावः नास्ति तथा च अल्पसंख्यकाः विधेः संरक्षणं प्राप्नुवन्ति। संसदीय कार्यमन्त्री उक्तवान् यत् देशे 6 अल्पसंख्यकसमुदायानां कल्याणाय बहवः योजनाः प्रचलन्ति। प्रधानमन्त्री नरेन्द्र मोदी नवदिल्ल्यां मुख्य सचिवानां चतुर्थस्य राष्ट्रिय सम्मेलनस्य अध्यक्षतां करोति। यः 3 दिवसात्मकस्य सम्मेलनस्य आरम्भः अवधत्। अस्मिन् सम्मेलने राज्ये सह सम्बद्धं विकास कार्यक्रमस्य परिकल्पना कार्यान्वयनं च सुसंगत कार्याणि चापि केन्द्रीक्रियते। वन नेशन वन इलेक्शन इत्यनेन सम्बद्धं विधेयकद्वयं सोमवासरे लोकसभायां प्रस्तोष्यते। केन्द्रीय विधिमन्त्री अर्जुन राम मेघवालः 39-100तमं संविधान संशोधन विधेयकम् अथ च केन्द्र शासित क्षेत्र संशोधन विधेयकं लोकसभायां प्रस्तोष्यति। पूर्व राष्ट्रपति रामनाथ कोविन्दस्य अध्यक्षतायाम् उच्चस्तरीय समित्याः राजनैतिक दलानां विशेषज्ञानां च सहितैः सर्वैः हितधारकैः सह व्यापक विमर्शः कृतः। एकं राष्ट्रम् एकं निर्वाचनम् इति सिद्धान्तः 2 चरणयोः कार्यान्वितः भविष्यति। प्रथमचरणस्य लोकसभा विधानसभा चेति निर्वाचनं युगपत् भविष्यति। सामान्य निर्वाचनात् 100 दिनानन्तरे पंचायत नगरपालिका इत्यादीनां स्थानीय संस्थानां निर्वाचनं भविष्यति। भारतीय रिजर्व बैंक इत्यनेन सम्पार्श्विक मुक्त कृषिऋणानां सीमां 1.6 लक्ष रूप्यकात् 2 लक्ष रूप्यकाणि यावत् वर्धितानि। योजनेषा आगामि वर्षस्य जनवरी मासस्य प्रथमदिनात् आरभ्य प्रभाविनी भविष्यति। कृषि कृषक कल्याण मन्त्रालयेन विज्ञप्तौ उक्तं यत् एषः निर्णयः कृषकाणाम् उपरि कृषिनिवेशानां वर्धमानव्ययस्य च प्रभावं स्वीकरोति। दक्षिण कोरियायाम् अद्य संसदा राष्ट्रपतिः यून सुक योल इत्यस्य अल्पकालिक सैन्यविधिः इति मार्शल लॉ इत्यस्य घोषणायां महाभियोगाय मतदानम् अभवत्। महाभियोगस्य पक्षे 4+200 विपक्षे 85 मतैः राष्ट्रियसभायां प्रस्तावः पारितः। संसदा अस्य महाभियोगस्य अनन्तरं राष्ट्रपतिः यूनस्य अधिकाराः तावत्पर्यन्तं स्थगिताः भविष्यन्ति यावत् संवैधानिक न्यायालयः तस्य पुनर्स्थापनं वा पदात् निष्कासनम् इत्यस्य निर्णयं न करोति। वार्तावाहिन्यानुसारम् अस्मिन् काले कथितस्य देशद्रोहस्य आपराधिक अनुसन्धानस्य अधीनः राष्ट्रपतिः यून इत्ययं यावत् न्यायालयः निर्णयं न ददाति तावत् अवकाशे एव भविष्यति। यदि न्यायालयेन सह निष्कासितः भवति तर्हि तस्य स्थाने 6 दिवसेषु निर्वाचनं भवितुमर्हति। यदि न्यायालयेन समर्थितं भवति तर्हि यूनः दक्षिण कोरियायाः इतिहासे द्वितीयः राष्ट्रपति भविष्यति यः महाभियोगद्वारा पदात् निष्कासितः भविष्यति। तर्हि
सप्तदशोत्तर-द्विसहस्रतमे वर्षे पूर्वराष्ट्रपतिः पार्क ग्यून हे इत्यस्य अनन्तरं राष्ट्रपतिं यूम मार्शल इत्यनेन प्रकरणेन पदात् निष्कासितः अन्यतमः राष्ट्रपतिः भविष्यति। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर चल दूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। प्रधानमन्त्री नरेन्द्र मोदी इत्यनेन अद्य चलच्चित्र अभिनेता राज कपूरस्य 100तमे जन्मदिवसावसरे हार्दिक्या श्रद्धाञ्जलिः समर्पिता। एकस्मिन् अन्तर्जालीय पटल सन्देशे प्रधानमन्त्रिणा उक्तं यत् राज कपूरः न केवलं चलच्चित्र निर्माता अपितु सांस्कृतिक दूतः अपि आसीत्, येन वैश्विक मञ्चे भारतीय चलच्चित्रं शीर्षस्थाने उपस्थापितम्। प्रधानमन्त्री नरेन्द्र मोदी राज कपूरस्य चलच्चित्रं प्रति अपार समर्पणस्य प्रशंसाम् अकरोत्। असौ प्रोक्तवान् यत् तस्य चलच्चित्रेषु कला, भावः, सामाजिक चिन्ता समेत्य सामान्यजनानाम् आकांक्षाः, संघर्षाः च चित्रिताः। प्रधानमन्त्रिणा राज कपूरस्य चलच्चित्रेषु सशक्तपात्राणां मधुरगीतानां च उल्लेखः कृतः, ये अद्यापि विश्वस्य चलच्चित्रप्रेमिणः आकर्षयन्ति। वायुसेना प्रमुखः अमरप्रीत सिंहः अद्य नवनियुक्ताधिकारिणः भविष्यस्य नेतारः, सेनापतयः च भवितुं प्रेरितवान्। हैदराबादस्य समीपे डुण्डीगलनगरस्य वायुसेना अकादम्यां पासिंग आउट परेड इत्यस्य समीक्षानन्तरं प्रवदन् सः अवदत् यत् उड्डयन अधिकारिणः भावि नेतारः, सेनापतयः च सन्ति। न केवलं वायुयोद्धा, ते च भारतीय वायुसेनायाः भाग्यस्य निर्णयम् अपि करिष्यन्ति। सः अवदत् यत् विशालं दायित्वं तेषां जीवने प्रेरकं कारकं भवतु। सः भारतीय वायुसेनायाः अभियानस्य अखण्डतायाः, उत्कृष्टतायाः च मूलमूल्यानां पालनं कर्तुम् आग्रहं कृतवान्। भारतीय वायुसेनायाः, भारतीय नौसेनायाः, तटरक्षकस्य च विभिन्न विभागानां 270 विमान कैडेट इत्यनेन सह मित्रदेशेभ्यः एकेन अधिकारिणां वायुसेना अकादमीयां स्वस्य पूर्व आयोग प्रशिक्षणं सम्पन्नं कृतम्। सः उड्डयन कैडेट इत्येभ्यः प्रशिक्षुभ्यः विंग ब्रेविड च प्रदत्तवान्। उपराष्ट्रपतिः जगदीप धनखड़ा भारतीय प्रजातन्त्रम् अभिव्यक्तिः, संवादस्य सन्तुलनं च प्रख्यापितवान्। लोकतन्त्रस्य विकासः न केवलं व्यवस्थासु अपितु मौलिकमूल्येषु अपि भवति इत्यपि सः बोधितवान्। उपराष्ट्रपतिः अद्य नवदिल्ल्यां भारतीय डाक दूरसञ्चार लेखा वित्त सेवायाः 50तमं स्थापना दिवस कार्यक्रमं सम्बोधितवान्। सः उक्तवान् यत् अभिव्यक्तिः, सञ्चारः च परस्परं पूरकौ स्तः। तयोः मध्ये सामञ्जस्यं सफलतायाः कुञ्जिका अस्ति। ब्रिस्बेन नगरे भारत ऑस्ट्रेलिया देशयोः मध्ये बॉर्डर गवास्कर ट्रॉफीति क्रीडायाः तृतीया निकषस्पर्धायाः प्रथमदिनस्य क्रीडा वर्षाकारणात् समयात् पूर्वमेव समाप्तम् इति घोषितम् आसीत्। प्रथमचक्रे ऑस्ट्रेलिया दलेन हानिं विनैव 28 धावनाङ्काः विनिर्मिताः। भारतं प्रातःकाले पणकं विजित्य कन्दुकक्षेपणं निश्चितवान्। तदनन्तरं वर्षाकारणात् क्रीडा अनेकवारं स्थगिता जाता। श्वः द्वितीय दिवसस्य क्रीडा अर्धघण्टा पूर्वम् आरप्स्यते। मुख्यवार्ताः पुनरेकवारम्। भारतीय संविधानस्य 75 वर्षाणां गौरवपूर्णयात्रायाः विषये अद्य पुनः लोकसभायां विशिष्टचर्चा समारब्धा। वन नेशन वन इलेक्शन इत्यनेन सम्बद्धं विधेयकद्वयं सोमवासरे लोकसभायां प्रस्तोष्यते। भारतीय रिजर्व बैंक इत्यनेन सम्पार्श्विक मुक्त कृषि ऋणानां सीमां 1.6 लक्ष रूप्यकात् 2 लक्ष रूप्यकाणि यावत् वर्धितानि। दक्षिण कोरियायाम् अद्य संसदा राष्ट्रपतिः यून सुक योल इत्यस्य अल्पकालिक सैन्यविधीति मार्शल लॉ इत्यस्य घोषणायां महाभियोगाय मतदानम् अभवत्। अपि च ब्रिस्बेन नगरे भारत ऑस्ट्रेलिया देशयोः मध्ये बॉर्डर गवास्कर ट्रॉफीति क्रीडायाः तृतीया निकषस्पर्धायाः प्रथमदिनस्य क्रीडा वर्षाकारणात् समयात् पूर्वमेव समाप्तम् इति